चकार सख्यं रामेण प्रीतिश्चैवाग्निसाक्षिकम् ततो वानरराजेन वैरानुकथनं प्रति रामायावेदितं सर्वं प्रणयाद्दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवधं प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवः शङ्कितश्चासीत् नित्यं वीर्येण राघवे राघवप्रत्ययार्थं तु दुन्दुभेः कायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्थि महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनम् बिभेद च पुनः सालात् सप्तैकेन महेशुना गिरिं रसातलं चैव जनयन् प्रत्ययं तदा ततः प्रीतमनोस्तेन विश्वस्तस्त महाकपिः किष्किन्धां रामसहितो जगाम च गुहां तदा ततो गर्जद्वरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महता निर्जगाम हरीश्वरः अनुमान्य तदा तारां सुग्रीवेण समागतः निजघान च तत्रैनं शरेणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाहवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत् स च सर्वान् समानीय वानरान् वानरऋषभः दिशः प्रख्यापयामास दिदृक्षुर्जनकात्मजाम् ततो गृध्रस्य वचनात् सम्पातेर्हनुमान् बली शतयोजनविस्तीर्णम् पुप्लुवे लवणार्णवम् तत्र लङ्काम् समासाद्य पुरीं रावणपालिताम् ददर्श सीताम् ध्यायन्तीम् अशोकवनिकाम् गताम् निवेदयित्वाभिज्ञानम् प्रवृत्तिम् च निवेद्य च समाश्वास्य च वैदेहीम् मर्दयामास तोरणम् पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि शूरमक्षम् च निष्पिष्य ग्रहणम् समुपागमत् अस्त्रेणोन्मुक्तमात्मानम् ज्ञात्वा पैतामहाद्वरम् मर्शयन् राक्षसान् वीरो यन्त्रिणस्तान्यदृच्छया ततो दग्ध्वा पुरीं लङ्कामृते सीतां च मैथिलीम् रामाय प्रियमाख्यातुम् पुनरायान्महाकपिः सोऽभिगम्य महात्मानम् कृत्वा रामम् प्रदक्षिणम् न्यवेदयदमेयात्मा दृष्ट्वा सीतेति तत्त्वतः ततः सुग्रीवसहितो गत्वा तीरम् महोदधेः समुद्रम् शोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानम् समुद्रः सरिताम् पतिः समुद्रवचनाच्चैव नलम् सेतुमकारयत्